ನಮಸ್ಕಾರ ಭಕ್ತರೇ ನರಸಿಂಹ ಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಇಂದು ನಾವು ಕೇಳೋಣ ಈ ಮಂತ್ರವು ತುಂಬಾ ವಿಶೇಷವಾದ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಗ್ರಹ ಪೀಡೆಯಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಭಕ್ತರಿಗೆ ಅಭಯದವರ ದಾನ ಸಿಗುತ್ತದೆ ಧೈರ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಋಣದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಸಾಧ್ಯವಾದರೆ ಪ್ರತಿ ಬುಧವಾರ ಕೇಳಿ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಯಾರು ಮರಣ ಸಮಯದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರನ್ನು ತಿಳಿಯುತ್ತಾರೆ ಎಂದು ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಭೂತಾಧಿ ದೈವಂ ಮಾಂ ಸಾಧಿ ವಿದುಹು ಪ್ರಯಾಣ ಕಾಲೇ ದೇವಿ ದುರ್ಯುಕ್ತ ಚೇತಸಃ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಆಧಿಭೂತ ಆದಿ ಯಜ್ಞಗಳಿಂದ ಸಹಿತವಾದ ನನ್ನನ್ನು ತಿಳಿದವರು ಯುಕ್ತಚಿತ್ತರಾಗಿ ಮರಣ ಸಮಯದಲ್ಲಿ ಸಹ ನನ್ನನ್ನು ತಿಳಿದವರು ಆಗುತ್ತಾರೆ ಎಂದು ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಭಕ್ತರೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ನರಸಿಂಹದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये ग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् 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 श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानाम भयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनृसिंहम् महावीरम् नमामि ऋणमुक्तये